अथ श्री द्वादशज्योतिर्लिङ्गस्मरणम्। सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम्, उज्जयिन्यां महाकालमोङ्कारममलेश्वरम्, परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम्, सेतुबन्धे तु रामेशं नागेशं दारुकावने, वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे, हिमालये तु केदारं घुष्मेशं च शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः, सप्तजन्मकृतं पापं स्मरणेन विनश्यति। सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम्, उज्जयिन्यां महाकालमोङ्कारममलेश्वरम्, परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम्, सेतुबन्धे तु रामेशं नागेशं दारुकावने, वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे, हिमालये तु केदारं घुष्मेशं च शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः, सप्तजन्मकृतं पापं स्मरणेन विनश्यति। सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम्, उज्जयिन्यां महाकालमोङ्कारममलेश्वरम्, परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम्, सेतुबन्धे तु रामेशं नागेशं दारुकावने, वाराणस्यां तु विश्वेशं त्र्यम्बकं गौतमीतटे, हिमालये तु केदारं घुष्मेशं च शिवालये। एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरः, सप्तजन्मकृतं पापं स्मरणेन विनश्यति।